नववर्षविषये मम विवक्षा वर्तते। संसारे या तिथि क्रमणिका मन्यते तस्याम् अद्य पञ्चविंशति-उत्तरं-द्विसहस्रतमवर्षस्य प्रारम्भिका तिथिः। अतः अद्य नववर्षस्य उपलक्ष्यः अस्ति। अद्य ईसाईजनाः भ्रमणार्थं गच्छन्ति, विलसन्ति तथा च आनन्देन अयं दिवसम् आयोजयन्ति। इदं तु वैश्विकवृत्तिर्वर्तते। अस्माकं भारतीयनववर्षः चैत्रवर्षे शुक्ले पक्षे प्रतिपदायां तिथौ आयाति। तस्यां धरा अतीव प्रफुल्लिता भवति। नवीनैः पल्लवितैः पुष्पैः तथा च वृक्षैः सुशोभिता भवति। वसन्तसमागमे वातावरणम् अतीव मनोहरं भवति। अस्माकं तत्त्वद्रष्टाः ऋषयः ईदृशं समयं नववर्षस्य कृते चयितवन्तः, यः नववर्षस्य कृते स्वयं सिद्धो अस्ति। अस्माकं जीवनस्य तु प्रत्येकं दिवसं नववर्षरूपम् इव अस्ति। पर्व तस्मादेव उच्यते यतो हि अस्मिन् दिवसे वयं स्वस्य कर्तव्यपथेन प्रेरणया च पूरयिता भवेम। अतः केचित् परमया दिवसाः ईदृशाः भवन्ति यस्मिन् वयं स्वस्य आकलनं कुर्मः। यद् गतेषु दिवसेषु मया समयस्य कति उपयोगः कृतः, इदानीं मम कः लक्ष्यः वर्तते, तथा भविष्ये अग्रिमे वर्षे आगत्सु दिवसेषु मया कः सामर्थ्यः अर्जितव्यः। यावत् वयम् अस्यां धरायाम् आगच्छामः तावत् शिशिरवसन्तौ पुनरायातः। प्रतिवर्षे प्रतिदिवसे सूर्यः चन्द्रश्च चतुर्विंशतिहोरायाम् अस्माकं जीवितस्य एकं दिवसम् एकं रात्रिं च नीत्वा सदा कृते गच्छतः तथा नैव पुनरायातः। इदं भावं महर्षि भर्तृहरिः कथयन्ति। यमपि मम सतीर्थमिदं श्लोकं स्मरणमस्ति, सः मया सह गायतु। आयुर्नश्यति पश्यतां प्रतिदिनं, याति क्षयं यौवनं, प्रत्यायान्ति गताः पुनर्न दिवसाः, कालो जगद्भक्षकः, लक्ष्मीस्तु यतरङ्गभङ्गचपला, विद्युज्जलं जीवितं, तस्मान् मां शरणागतं शरणतः, त्वं रक्ष रक्षाधुना। प्रतिदिवसे अस्माकम् आयोर्रेखः दिवसः भिन्नः भवति। क्रमशः कौमार्य यौवन वार्धक्य आयान्ति तथा च गच्छन्ति, नैव पुनरायातः। कालः सर्वान् मनुष्यान् भुक्त्वापि बुभुक्षितो अस्ति। इदं जीवनं विद्युदिव चलायमानं वर्तते। अतो हे शरणद, अस्माकं अस्याम् अल्पस्थाय्यां जीविते सन्मार्गे आरोह्य। क्रमशः इदानीं पञ्चविंशतितमः वर्षः प्रारब्धः, अग्रे षड्विंशतिः, अनेन क्रमेण 7-8 आगमिष्यन्ति। कालस्य गतिः कुटिला वर्तते। अतः अस्यां कौटिल्यां काले अस्माभिः कश्चित् ईदृशः कार्यः कीर्तिमानः स्थापितव्यः, यं वयम् अग्रे गच्छामः तथापि सर्वे जनाः अस्मान् स्मर्यात् इति एभिर्व विचारैः अहम् आत्मानं विरमामि।